श्रीवीराय नमः श्री गुरोद्गुरुतराय नमः श्री गरिष्ठाय नमः श्री वरिष्ठाय नमः श्री महिष्ठाय नमः श्री महात्मने नमः रामदत्तात्रेयपरब्रह्मणे नमो नमः श्री सद्गुरुभ्यो नमः नामपूजां समर्पयामि नवेन्दुवृक्षैरिवसान्त्यकालो दीपयद्गुरोत्वाभिहदीपजामि त्वया जडे वैजनकम्पयामिभो सम्मिल्पयं स्वकिरभिप्रदीप्यताम् नीराजनं सन्दर्शयामि अस्तु राजवस्त्रराजं कौशेजकं स्वर्णदशाग्रचित्रितं क्षौमं महायोगगुरोस्तं समर्पयेते खिलदेवतार्थं यद्यर्पजादेवतमुप्रसादात् सुखं नवं वा घनमे भवाद्यते तत्ते अर्पणं तुच्छमतस्वदानं तुभ्यं गुरोवां परिवेदयामि श्रीसद्गुरुभ्यो नमः राजसमर्पयामि फलं मनोरथफलं पुत्रपौत्रप्रवर्धनम् यस्मात् तस्मात् शिवं मे स्यात् अतः शान्तिं प्रयच्छ मे नन्दपुष्पं यो हृत्सरोजान्तरसूक्ष्मान्तरप्रतिष्ठितार्यष्टयशीर्षभागे नीलमेघान्तरविद्युदाथे भातिस्वराट्टं गुरुदेवमीडे श्रीसद्गुरुभ्यो नमः मन्त्रपुष्पं समर्पयामि अनेन लघुपूजनेन श्रीसद्गुरुः प्रीयताम्